कल्याणोल्लाससीमा कलयतु कुशलं कालमेघाभिरामा काचित् साकेतधामा अवगहनगति श्रान्तविश्रान्तिधामा सौन्दर्यक्रीडकामा धृतजनकसुता सादरा पाङ्गदामा दिक्षु प्रख्यात भूमा दिविशदभिनुता देवता रामनामा। सर्वेभ्यो नमः। भासस्य प्रतिमानाटकस्य प्रथमाङ्कस्य कथां अश्रौष्म। तत्र श्रीरामः कैकेय्याः वचनानुसारेण अरण्यं गन्तुं प्रवृत्तः। सीता तम् अनुसृतवती। लक्ष्मणोऽपि ताभ्यां सह अरण्यं गन्तुं सिद्धोऽभवत्। त्रयः अपि ते ततः प्रस्थिताः इति कथां वयम् अद्राक्ष्म। इदानीं द्वितीयाङ्कस्य विचारः प्रस्तूयते। श्रीमद् रामायणे अयोध्याकाण्डमेव हृदयसदृशं। तत्रैव करुणरसस्य प्रवाहः दृश्यते। पिता दशरथः श्रीरामेण नियुक्तः कथं विललाप, कथं सः इमं लोकं तत्याज इति कथा तत्र अतीव हृदय विद्राविणी वर्तते। सैव कथा अत्र द्वितीयाङ्के प्रस्तूयते। तत्र नाटकेषु अङ्कस्य आरम्भात् प्राक् प्रवेशकः, विष्कम्भकः इत्यादि मध्ये किञ्चित् प्रदर्श्यते। तथा अत्र मिश्रविष्कम्भकः इति आरम्भः। मिश्रविष्कम्भकः इति किमर्थं कथ्यते? शुद्धविष्कम्भकः इति चेत् तत्र पात्राणि सर्वाणि संस्कृते एव भाषन्ते चेत् शुद्धविष्कम्भकः इति। यदि कश्चित् संस्कृतभाषायां भाषते, अन्ये प्राकृतभाषाम् उपयुज्यते, तर्हि तस्य दृश्यस्य मिश्रविष्कम्भकः इति नाम। तथा अत्र काञ्चुकीयः प्रतिहारी इति द्वयोः संवादः दृश्यते। काञ्चुकीयः संस्कृते भाषते, प्रतिहारी तु प्राकृते भाषते इति कृत्वा अस्य मिश्रविष्कम्भकत्वम्। तत्र काञ्चुकीयः प्रविश्य वदति, भो भोः प्रतिहारव्यापृताः स्वेषु स्वेषु स्थानेषु अप्रमत्ता भवन्तु भवन्तः। प्रतिहारो नाम द्वारं, प्रतिहारव्यापृताः दौवारिकाः, द्वारपालकाः सर्वेपि ते अप्रमत्ताः जागृताः तिष्ठन्तु इति वदति काञ्चुकीयः। तदा प्रतिहारी प्रविश्य पृच्छति, अद्य किम् एदम् इति प्राकृतभाषायाम्, आर्या किमेतत् इति सा पृच्छति। तदा काञ्चुकीयः वदति, एष हि महाराजः सत्यवचनरक्षणपरं रामम् अरण्यं गच्छन्तम् उपावर्तयितुम् अशक्तः पुत्रविरहशोकाग्निना दग्धहृदयः उन्मत्त इव बहु प्रलपन् समुद्रग्रहे शयानः अस्ति।
यद्यपि दशरथस्य इच्छा नासीत् रामम् अरण्यं प्रेषयितुं, किन्तु कैकेय्याः वचनेन बद्धः तथा आज्ञापयामास। अतः रामः गतः। इदानीं तु पुत्रविरह शोकाग्निना दन्तह्यमान हृदयः दशरथः तद्दुःखं सोढुं न शक्नोति। अत एव सः वदति उन्मत्त इव प्रलपन् इति। यथा नष्टबुद्धिः उन्मत्तः प्रलपति तथा। एवं समुद्रग्रहके शयानः किं करोति तत्र तं वर्णयति काञ्चुकीयः। मेरुश्चलन्निव युगक्षय सन्निकर्षे शोषं व्रजन्निव महोदधिरप्रमेयः सूर्यपतन्निव च मण्डलमात्रलक्ष्यः शोकाद्भृशं शिथिलदेहोति नरेन्द्रः। मेरुना साकं दशरथस्य उपमा। मेरुः अचलः, किन्तु यदि मेरुः चलति तदा कीदृशं दृश्यं स्यात्। तादृशः अयं दशरथः। मेरुः कदा चलति? युगक्षय सन्निकर्षे, प्रलयकाले यदा युगान्तः भवति तदा पर्वताः अपि चलन्ति इति। अतः युगक्षय सन्निकर्षे चलन् मेरुः इव महोदधिः अप्रमेयः महोदधिः शोषं व्रजन्निव। समुद्रस्य शोषणं वयं कदापि न अपश्यामः, तथापि प्रलयकाले तथा भवति इति कथयन्ति। तथा शोषं व्रजन् महोदधिरिव महासमुद्र इव सागर इव। एवं सूर्यः सर्वदा तत्र तिष्ठति, किन्तु प्रलयकाले सः अपि पतति इति प्रसिद्धिः। अतः मण्डलमात्रलक्ष्यः पतन्निव सूर्यः अयं दशरथः दृश्यते। शोकात् भृशं शिथिलदेहमति। देहः किं शक्तः अशक्तः इति निश्चेतुमपि तस्य शक्तिर्नास्ति। शोकाग्निः तथा तं दहति इति कृत्वा तादृशः नरेन्द्रः समुद्रग्रहके शेदे इति वदति काञ्चुकीयः। एवं गतः महाराजः इति प्रतिहार्याः अपि विस्मयः भवति। गच्छ आर्या तथा। तदा समग्रायाः अयोध्यायाः चित्रं ददाति काञ्चुकीयः एकस्मिन् पद्ये। नागेन्द्रायवसाभिलाष विमुखाः शास्त्रेक्षणाः वाजिनः केशाशून्यमुखाः सवृद्धवनिता बालाश्च पौराजनाः त्यक्ताहारकथाः सुदीनवदनाः रन्नन्त उच्चैर्दिशः रामो याति यया सदा रसहजः तामेव पश्यन्त्यमी। तत्र न केवलं मनुष्याः अपि तु अयोध्यायां स्थिताः प्राणिनः अपि श्रीरामगमनेन दुःखभरिताः। अतः नागेन्द्राः गजाः यवस अभिलाष विमुखाः। यवसः इति तेषाम् आहारः, गजानाम् आहारः। तादृश तस्मिन् अभिलाष एव नास्ति। वाजिनः अश्वाः सहस्रेक्षणाः, तेषां नेत्रेषु अश्रूणि दृश्यन्ते। केशाशून्यमुखाः, वाजिनां घोषः हेषा इति कथ्यते। हेषा ह्रेषा च वाजिनाम्। हेषा शून्यमुखाः, तेषां मुखे इदानीं हेषा नास्ति, सर्वथा दुःखिताः। सवृद्धवनिता बालाश्च पौराजनाः त्यक्त आहारकथाः।
कस्यापि भोजने वा पाने वा आसक्तिः नास्ति। पौराणां सर्वथा तत्र निरासक्तिः जाता। सुदीनवदनाः तेषां मुखानि दीनानि दृश्यन्ते। क्रन्दन्तः उच्चैः उच्चैः क्रन्दन्ति रुदन्ति। दिशा रामो याति यया यया दिशा यया दिशया रामः यातः तामेव दिशां पश्यन्ति। अत्र गतः रामः वयं किं कुर्मः इति अयोध्यायाः स्थितिः एतादृशी जाता। अतः अहमपि महाराजस्य समीपवर्ती भविष्यामि इति। तत्र महाराजेन साकं कौसल्या वर्तते, सुमित्रा वर्तते। अयं महाराजः महादेव्या, महादेवी इति कौसल्या पट्टाभिषिक्ता महिषी सा महादेवी, तथा सुमित्रया च सुदुस्सहमपि पुत्र विरह समुद्भवं शोकं निगृह्य आत्मानमेव संस्थापयन्तीभ्याम् अन्वास्यमानः सेव्यमानः तिष्ठति। कष्टा खलु अवस्था वर्तते। एष महाराजः पतत्युत्थाय चोत्थाय, उत्तिष्ठति अधः पतति, उत्थाय उत्थाय पतति। हा हा इति उच्चकैः विलपति। दिशं पश्यति तामेव यया यातो रघुत्वः। रघुत्वः रघूणां पतिः, रघुपतिः रामः यया दिशा यातः तामेव दिशं पश्यति अयं दशरथः इति। एतावान् मिश्रविष्कम्भकः इति। एवं कृत्वा तत्र राजानं प्रवेशयति। सहसा राज्ञः प्रवेशः अनुचितः इति कृत्वा मिश्रविष्कम्भके राज्ञः प्रवेशं सूचयित्वा ततः राज्ञः प्रवेशः। तत्र अस्य क्रन्दनं, दशरथस्य क्रन्दनमेव आरभ्यते। आवत्स राम जगतां नयनाभिराम, आवत्स लक्ष्मण सुलक्षण सर्वगात्र, साध्वी मैथिली प्रतिष्ठित चित्तवृत्ते, हा हा गतः किल वनं बत मे तनूजाः। एकैकमपि रामं लक्ष्मणं सीतां सर्वानपि एवं संबोध्य न कोऽपि अस्ति, त्रयोऽपि गताः किल बत मे तनूजाः गताः। चित्रमिदं भोः यत् भ्रातृस्नेहात् पितृविमुक्तस्नेहोऽपि तावत् लक्ष्मणं द्रष्टुमिच्छामि। लक्ष्मणस्य भक्तिः आसीत् रामे न दशरथे। मूलरामायणे बध्यतामपि इति वाक्यं वर्तते। एवञ्च तत् भ्रातृस्नेहात् लक्ष्मणः पितृस्नेहं त्यक्तवान्, तथापि पितुः सुते प्रीतिस्तु तावती एव वर्तते। तादृशमपि लक्ष्मणम् इदानीं द्रष्टुमिच्छामि। वधू वैदेही रामेणापि परित्यक्तो लक्ष्मणेन च गर्हितः, अयशो भाजनं लोके परित्यक्तः त्वयाप्यहम्। रामेण परित्यक्तः, लक्ष्मणेनापि गर्हितः, गर्हापूर्वं परित्यक्तः। अहम् अयशो भाजनं, भाजनं नाम पात्रम्, अहम् अकीर्तेः पात्रम्। इदानीं हे सीते मैथिली, त्वयापि अहं विमुक्तः किं, परित्यक्तः किं। पुत्रः राम, वत्सः लक्ष्मण, वधू वैदेही प्रयच्छत मे प्रतिवचनम्।
अहम एतावद् वच्मि, भवन्तः न किमपि वदन्ति, किञ्चित् प्रतिवचनं दीयताम् इति प्रार्थयति। शून्यमिदं न मे कश्चित् प्रतिवचनं ददाति, न कोऽपि मम प्रतिवचनदाने अत्र वर्तते। कौसल्या मातः क्वासि, अयं भाषस्य विशेषः। कालिदासे वा भवभूतौ वा वयम् एतादृशं प्रयोगं न पश्यामः। रामं प्रति कौसल्या मातः इति वदति। कौसल्या माता यस्य सः, कौसल्या मातः एवं सुमित्रा मातः इति लक्षणं प्रति वदति। कौसल्या मातः क्वासि, हे राम पवर्तसे, सत्यसन्धा, जितक्रोधा, विवत्सरा, जगत्प्रिया, गुरुशुश्रूषणे युक्ता, प्रतिवाक्यं प्रयच्छमे, एकं वचनं ब्रूहि भोः पुत्र, श्रोतुमिच्छामि इति प्रार्थयति। क्वासौ सर्वजन हृदय नयनाभिरामो राम। रामस्य गुणाः अतीव प्रियाः दशरथस्य, अतः वदति क्वासौ मयि गुरुवनुवृत्तिः, गुरोः अनुवृत्तिः कर्तव्या इति मम विधेयः रामः क्वासौ प्रवर्तते। क्वासौ शोकार्तेषु अनुकंपा, क्वासौ तृणवत् अगणित राज्यैश्वर्यः। अन्ये सर्वेपि राज्यम् ऐश्वर्यं च कामयन्ते, मम राज्यं भवतु, मम ऐश्वर्यं भवतु, तदर्थं मातापितरौ पूजयन्ति। किन्तु अयं रामः तथा न, तृणवत् राज्यैश्वर्यं गणितवान्। पुत्र राम, वृद्धपुत्रं मां परित्यज्य किम् असम्बद्धेन धर्मेण ते कृत्यं, धर्मम् अनुसरामि इति भवान् अरण्यम् अगच्छत्। वृद्धस्य पितुः विचारं परित्यज्य धर्मं किमर्थम् अनुसरसि? अयं प्रथमः धर्मः खलु, पितुः शुश्रूषणं नाम। असम्बद्धः अयं धर्मः, तेन तव किं कृत्यम्? आधिकर्तव्यम्। सूर्य इव गतो रामः, सूर्यं दिवसैव लक्ष्मणोऽनुगतः, सूर्य दिवसावसाने छायेव न दृश्यते सीता। रामः सूर्य इव, सूर्य इव गतो रामः। यदा सूर्यः गच्छति दिवसः क्व तिष्ठति, तेन साकं दिवसोऽपि गच्छति। तदनन्तरं दिवसावसाने यथा छाया न दृश्यते तथा सीतापि न दृश्यते। वयं दिवसे यदि चरामः अस्माकं छाया तत्र दृश्यते, किन्तु दिवसावसाने छायापि नश्यति। तथा सीतापि गता। ओह, कृतान्त हतका। हतका इति शब्दः यदा निन्दा कर्तव्या तदा प्रयुज्यते। कृतान्त हतका, यम हतका इति यमं प्रति निन्दा, कृतान्तः इति यमः। यस्य कस्यापि विषये निन्दा कर्तव्या चेत् हतकशब्दः तस्य नाम्ना साकं संयुज्यते। तस्मात् कृतान्त हतका। अनपत्यावयं रामः पुत्रो अन्यस्य महीपते, वने व्याघ्री च कैकेयी, त्वया किं न कृतं त्रयम्। एवं कर्तव्यमासीत्। वयम् अनपत्याः कर्तव्याः आस्म, तदा एतादृशं दुःखं मम न आपतेत्। एवं रामः अन्यस्य कस्यापि राज्ञः पुत्रः भवतु, तथा त्वया कर्तव्यमासीत्।
मम पुत्रः इति किमर्थं जातः, इदानीं तस्य वियोगेन अहमेवं दुःख्यामि। कैकेयी कस्मिंश्चित् वने व्याघ्रीरूपेण स्रष्टव्या आसीत्। एतत् त्रयं त्वया न कृतं, किं न कृतम् इति पृच्छति दशरथः। तदा समीपे स्थिता कौसल्या रुदितेन साकं, सा तु न सोढुं शक्नोति, पुत्रः वनं गतः, पत्युः इयं स्थितिः, उन्मत्तस्थितिः। अतः सा वदति, अलमिदानीं महाराजः अतिमात्रं संतप्य परवशमात्मानं कर्तुं। सत्यं दुःखं वर्तते, किन्तु अस्मिन् दुःखे अतीव संतप्य स्वस्यापि प्राणानां परित्यागः न कर्तव्यः। दुःखं वर्तते तत् सत्यमेव, तस्मात् अलं संतप्य संतापः मा भूत्। अलं खल्वो प्रतिषेधयो प्राचान्त्वा इति पाणिनेः सूत्रं वर्तते। तेन अलं संतप्य संतापः मा भूत् न कर्तव्यः, प्रतिषेधः तेन ज्ञायते। ननु सा तौ च कुमारौ महाराजस्य समयावसाने प्रेक्षितव्या भविष्यन्ति। तथा आशाराहित्यं मास्तु। 14 वर्षाणि गमिष्यन्ति, ततः रामः सीता लक्ष्मणः सर्वेपि आगमिष्यन्ति। महाराजः दशरथः पुत्रौ स्नुषाञ्च द्रष्टुं शक्ष्यति, तस्मात् एवं रोदनं न कर्तव्यम् इति समाधानं वदति कौसल्या। का त्वं भोः इति पृच्छति। तस्य उन्मत्तस्थितिः, समीपे स्थिता पत्नी इत्यपि न ज्ञायते। का त्वं भोः इति पृच्छति। सा वदति, अस्निग्धपुत्रप्रसविनी खलु अहम्। पुत्रं प्रसूतवती, किन्तु सः न स्निग्धः, न स्नेहसहितः। स्नेहं पूर्णतया परित्यज्य सः क्वापि गतः। तादृश अस्निग्धस्य पुत्रस्य प्रसविनी अहम्। किं किं सर्वजनहृदयनयनाभिरामस्य रामस्य जननी त्वमसि कौसल्या इति। सर्वजनहृदय अभिरामस्य, सर्वजननयन अभिरामस्य, हृदयस्यापि प्रियः नयनस्यापि प्रियः तादृशः रामः, तस्य रामस्य जननी कौसल्या त्वं। महाराज, सैव मंदभागिनी खल्वहम्। सत्यं रामस्य पत्नी, रामस्य माता, किन्तु अहं मंदभागिनी, मंदभाग्या, अल्पभाग्या। कौसल्ये सारवती खल्वसि, त्वया हि खलु रामः गर्भे धृतः। त्वम् अतीव शक्तिमती। सार शब्दः वर्तते, सारो बले दृढांशे च इति अमरकोशः। बलरूपः अर्थः अपि वर्तते। तव अतीव बलं वर्तते। किमर्थमिति चेत् त्वया गर्भे रामसदृशः सुतः धृतः। अहं हि दुःखमत्यन्तम् असख्यं ज्वलनोपमं नैव सोढुं न संहर्तुं शक्नोमि मुषितेन्द्रियाः। त्वं शक्नोषि, त्वं रामं प्रसूतवत्यपि तस्य विरहं तादृशम् अग्निं सोढुं त्वं शक्नोषि। मम तावती शक्तिः नास्ति। अहं हि दुःखम् अत्यन्तम् असख्यं ज्वलनोपमं। ज्वलनः अग्निः, ज्वलनोपमं दुःखम्, अग्निसमानं दुःखं हृदये सोढुं न शक्नोमि, नैव सोढुं न संहर्तुं शक्नोमि मुषितेन्द्रियः। इयम् अपरा का?
समीपे सुमित्रा स्थिता, त्वया साकम् अन्या काचित् स्त्री दृश्यते, सा का? महाराज, वत्सलक्ष्मण इति, वत्सलक्ष्मण माता इति वक्तुम् इच्छति। वत्सलक्ष्मण इति एतावत् यदा तया उक्तं तावदेव दशरथः वदति, कोसं कोसं लक्ष्मणः, लक्ष्मण वत्सलक्ष्मण न दृश्यते, भोः कष्टम् इति मूर्च्छति। देव्यौ ससम्भ्रममुत्थाय राजानम् अवलम्ब्यते। महाराज, वत्सलक्ष्मणस्य जननी सुमित्रा इति वक्तुं मया उपक्रान्तं। लक्ष्मणः अत्र वर्तते इति न, वत्सलक्ष्मणस्य जननी सुमित्रा इयम् इति वक्तुं मया उपक्रान्तं। तदा सुमित्रां प्रति वदति दशरथः, अयि सुमित्रे, तवैव पुत्रः सत्पुत्रो येन नक्तं दिवं वने रामो रघुकुलश्रेष्ठः छायैव अनुगम्यते। यत्र यत्र रामः गच्छति तत्र तत्र छायैव लक्ष्मणः अपि अनुगच्छति। स एव लक्ष्मणः श्रेष्ठः। तवैव पुत्रः सत्पुत्रः नक्तं दिवं, नक्तं च दिवा च नक्तं दिवम् अहर्निशम् इत्यर्थः। रामो रघुकुलश्रेष्ठः छायैव अनुगम्यते। तदा काञ्चुकीयः प्रविशति वार्तां वक्तुं। जयतु महाराजः, एष खलु तत्र भवान् सुमन्त्रः प्राप्तः। सुमन्त्रः रथे सीता रामलक्ष्मणान् उपवेश्य तत्र नीतवान्। सः इदानीं प्रतिनिवृत्तः, सुमन्त्रः आगतः। एष खलु तत्र भवान् सुमन्त्रः प्राप्तः इति वार्तां वदति। राजा तादृशे कष्टेपि सहसा उत्थाय सहर्षम्, हो यदि सुमन्त्रः आगतः तर्हि तेन साकं रामलक्ष्मणसीताः अपि आगताः इति तस्य भावः। अपि रामेण सह खलु, रथेन सह। कथं तद्? केवलं रथेन इत्युक्त्वा मूर्छितः भवति। महाराज समाश्वसिः समाश्वसिः। तदा काञ्चुकीयः वदति, ओः कष्टम्, ईदृग्विधाः पुरुषविशेषाः ईदृशीम् आपदं प्राप्नुवन्ति इति विधिः अनतिक्रमणीयः। यः दशरथः युद्धे, देवासुरयुद्धे इन्द्रस्यापि साहाय्यं कृतवान्, यः दशरथः समुद्रपर्यन्तां भूमिं शशास, तादृशस्य दशरथस्य एतादृशी स्थितिः। सामान्याः मानवाः एतादृशी स्थितिं प्राप्नुवन्ति इति चेत् तदन्यत्, किन्तु पुरुषविशेषः दशरथः, सः अपि ईदृशां स्थितौ वर्तते। विधिः अनतिक्रमणीयः, न कोऽपि विधिं भङ्क्तुं शक्नोति। महाराजा समाश्वसि समाश्वसि, किञ्चित् समाश्वसि। बालाके सुमन्त्रः एक एव ननु प्राप्तः। बालाकिः इति तस्य काञ्चुकीयस्य नाम। हे बालाके, सुमन्त्रः एक एव ननु प्राप्तः। महाराज अथ किम्? तदा राज्ञः अतीव कष्टं भवति। कष्टं भवति। शून्यप्राप्तो यदि रथो भग्नो मम मनोरथः, नूनं दशरथं नेतुं कालेन प्रेषितो रथः। यदि शून्यरथः सुमन्त्रः आगतः तर्हि मम मनोरथः भग्नः। रामं द्रक्ष्यामि, लक्ष्मणं द्रक्ष्यामि,
सीतां द्रक्ष्यामि इति मम मनोर्थः आसीत्। किन्तु रथः शून्यः प्राप्तः। तर्हि मम मनोरथस्य का गतिः? मनोरथः भग्नः। अहं दशरथं नेतुं कालेन यमेन प्रेषितः अयं रथः, न सुमन्त्रः रथमानीतवान्। यमरथः आगतः, दशरथः आगच्छ अस्माभिः सह यमलोकम्। एषा एव मम स्थितिः इति दशरथः दुःख्यति। तेन हि शीघ्रं प्रवेश्यतां। सः आगतः प्रवेश्यताम्। यदा ज्ञापयति महाराजः, धन्या खलु वने वाताः तटाकपरिवर्तिनः विचरन्तं वने रामं ये स्पृशन्ति यथा सुखम्। वने वाताः धन्याः। किमर्थम् इति चेत् ते तटाकं परितः तत्र अटन्ति, तदा विचरन्तं वने रामं यथेच्छं तं स्पृष्टुं शक्नुवन्ति वायवः। तेषां निरोधः न कोऽपि वर्तते। तयेव वाताः धन्याः। मम तादृशं भाग्यं नास्ति। अहं रामं स्पृष्टुं, रामम् आलिङ्गितुं न शक्नोमि। ते वायवः एव धन्याः। ततः सुमन्त्रः तत्र पश्यति, सर्वतः विलोक्य सशोकं वदति, एते भृत्या स्वानि कर्माणि हित्वा स्नेहाद् रामे जातबाष्पाकुलाक्षाः चिन्ता दीनाः शोकसन्दग्धदेहाः विक्रोशन्तं पार्थिवं गर्हयन्ति। सर्वे भृत्याः सेवकाः, तेषां नियतानि कर्माणि भवन्ति। तानि कर्माणि त्यक्तवन्तः। तानि कर्माणि हित्वा त्यक्त्वा रामे स्नेहात् जात बाष्प आकुलाक्षाः। सर्वेषां नेत्रे बाष्प एव दृश्यते। चिन्तादीनाः शोकसन्दग्धदेहाः पार्थिवः विक्रोशते, तम् एते निन्दन्ति, गर्हयन्ति। अनेनैव वृद्धेन दशरथेन रामः वनं प्रेषितः। केवलं पत्न्याः वचनं श्रुत्वा आकर्ण्य पुत्रं रामोऽपि रामं वनं प्रेषितवान्। सः परिस्थितिं विलोकयति। जयतु महाराजः भ्रातः सुमन्त्रा तमुद्दिश्य वदति। एकस्मिन्नेव पद्ये केचन शब्दाः दशरथस्य, केचन शब्दाः सुमन्त्रस्य। दशरथस्य प्रश्नः, सुमन्त्रस्य उत्तरम्। क्व मे ज्येष्ठो रामः इत्युक्त्वा दशरथः स्वयं वदति, नहि नहि युक्तमभिहितं मया। क्व ते ज्येष्ठो रामः? मम रामः इति वक्तुम् अधिकारः नास्ति। अहं तम् अरण्यं प्रेषितवान्। क्व ते ज्येष्ठो रामः प्रियसुतः सुतः सा क्व दुहिता विदेहानां भर्तुः। विदेहानां भर्तुः दुहिता सा क्व वर्तते। निरतिशय भक्तिर्गुरुजने सा, तस्याः सर्वदापि भक्तिः निरतिशया आसीत्। पवा सौमित्रिर्मां हतपितृकम् आसन्न मरणम् किमप्याहुः किन्ते सकल जन शोकार्णवकरम्। सकलानां जनानां शोकार्णवकरं ते किमपि आहुः, किमपि वदन्ति किम्? अनुक्त्वा गताः वा? किमपि आहुः?
महाराज मामैवम् अमङ्गलवचनानि भाषिष्ठाः अमङ्गल एतादृशसन्दर्भे अमङ्गलानि वचनानि न वक्तव्यानि स्थिरादेव तान् द्रक्ष्यसि केवलं 14 वर्षाणि 14 वर्षानन्तरं पुनः तान् द्रक्ष्यसि त्वं प्रत्यक्षाः भविष्यन्ति सत्यमुक्तम् अभिहितं मया सत्यम् अयुक्तम् अभिहितं मया मया यदुक्तं तद् अयुक्तम् इति राजा स्वयं चिन्तयति नायं तपस्विनाम् उचितः प्रश्नः तपस्वी रूपेण रामः लक्ष्मणः सीता इति त्रयः गताः तपस्विनां विषये सः क्व अयं क्व इति न प्रष्टव्यम् एतत् अयुक्तं किं तर्हि वक्तव्यम् अपि तपस्विनां तपो वर्धते एवं प्रष्टव्यं मया अपि तपस्विनां तपो वर्धते अपि अरण्यानि स्वाधीनानि विचरन्ति वैदेही न परितप्यते तदा सुमित्रा वदति सुमन्त्रा बहुवल्कल अलंकृत शरीर बालापि अबालचरित्रा भर्तुः सहधर्मचारिणी अस्मान् महाराजञ्च किञ्चित् नालपति सा तादृशी बाला वयसा बाला तथापि अबालचरित्रा सीता तादृशी सहधर्मचारिणी अस्मान् महाराजञ्च न किञ्चिदालपति सर्व एव महाराजम् इति आरभते ते सर्वेपि त्रयोपि महाराजम् इति सुमन्त्रः वक्तुम् आरभते राजा वदति न न न एवं न वक्तव्यम् श्रोत्र रसायनैः मम हृदयातर औषधैः तेषां नामधेयैरेव श्रावय एकैकस्यापि नाम उक्त्वा रामः किम् उक्तवान् लक्ष्मणः किं कृतवान् सीता किम् उक्तवती इति एकैकस्यापि नाम पुनः पुनः उक्त्वा मां वद सर्वे ते एवम् उक्तवन्तः इति मा वादीः यदा ज्ञापयति महाराजः आयुष्मान् रामः राम इति अयं रामः तन्नामश्रवणात् स्पष्टैव मे प्रतिभाति ततस्ततः रामनामश्रवणादेव रामः पुरस्तात् स्थितैव मे प्रतिभाति तन्नामश्रवणात् स्पष्टैव मे प्रतिभाति ततस्ततः आयुष्मान् लक्ष्मणः अयं लक्ष्मणः ततस्ततः आयुष्मती सीता जनकराजपुत्री इयं वैदेही रामः लक्ष्मणः सीता अयम् अक्रमः त्वया क्रमेण नोक्तं क्रमे दोषः कृतः सुमन्त्रः पृच्छति अतः कः क्रमः कथं वक्तव्यम् दशरथो वदति रामो वैदेही लक्ष्मणः इत्यभिधीयताम् रामः सीता लक्ष्मणः इति किमर्थम् रामलक्ष्मणयोर्मध्ये तिष्ठत्वत्रापि मैथिली बहुदोषाण्यरण्यानि सनाथैषा भविष्यति राम सीता लक्ष्मणः अयं क्रमः एवं क्रियते चेत् सीतायाः सदा रक्षा भवति पुरस्तात् भर्ता वर्तते पश्चात् देवरः वर्तते इति तस्याः रक्षा भवति तस्मात् रामः सीता लक्ष्मणः इति एवं वक्तव्यम् रामलक्ष्मणयोर्मध्ये तिष्ठत्वत्रापि मैथिली बहुदोषाणि अरण्यानि
सनाथैषा भविष्यति। यदि रामलक्ष्मणयोः मध्ये तिष्ठति तर्हि सनाथा भविष्यति। रामलक्ष्मणौ पुरस्तात् एषा एका इति चेत् अनाथा भविष्यति। एवं न वक्तव्यम्। यदा ज्ञापयति महाराजः तथैव वदिष्यामि। आयुष्मान् रामः अयं रामः। आयुष्मती जनकराजपुत्री इयं वैदेही। आयुष्मान् लक्ष्मणः अयं लक्ष्मणः। रामः रामः वैदेही लक्ष्मणः परिष्वजध्वं मां पुत्रकाः। माम् आलिङ्गतपुत्रकाः आलिङ्गनं कुर्वन्तु इति पृच्छति। सकृत् स्पृशामि वा रामं सकृत् पश्यामि वा पुनः गतायुरमृतेनेव जीवामीति मतिर्मम। यदि रामं सकृत् सकृत् नाम एकवारं सकृत् यदि रामं स्पृशामि सकृत् पुनः रामं यदि पश्यामि तदा गतायुरपि अमृतेन यथा पुनः जीवति तथा अहं जीविष्यामि। येषाम् आयुः समाप्तं तेभ्यः अमृतं दीयते चेत् किञ्चित् कालं पुनः जीविष्यन्ति। तथा मम यद्यपि आयुः गतं तथापि यदि रामशब्दः श्रूयते, यदि राममेकदा स्पृशामि, यदि राममेकदा पश्यामि तर्हि अहं जीविष्यामि। सुमन्त्रः वदति कथां शृङ्गिवेरपुरे रथात् अवतीर्य अयोध्याभिमुखाः स्थित्वा सर्व एव महाराजं शिरसा प्रणम्य विज्ञापयितुम् आरब्धाः। तत्र शृङ्गिवेरपुरे अन्तिमं दर्शनं। सुमन्त्रः तावत्पर्यन्तं गतः। ततः प्रतिनिवर्तस्व इति रामस्य आज्ञा। तदा अयोध्याभिमुखाः दशरथं कौसल्यां सुमित्रां कैकेयीं च अभिवन्दयितुं ते सर्वेपि अयोध्यादिशायां स्थिताः। तत्र शृङ्गिबेरपुरे रथादवतीर्य अयोध्याभिमुखाः स्थित्वा सर्व एव महाराजं शिरसा प्रणम्य विज्ञापयितुम् आरब्धाः। वाक्यानि वक्तुम् आरब्धाः किन्तु मुखात् एकमपि वचनं न निर्गतम्। कमप्यर्थं चिरं ध्यात्वा वक्तुं प्रस्फुरिताधरा बाष्पस्तम्भितकण्ठत्वात् अनुक्त्वैव वनं गताः। एवं वक्तव्यमिति चिन्ता वर्तते। कमपि अर्थं चिरं बहुकालं ध्यात्वा वक्तुं प्रस्फुरिताधराः तेषां मुखे अधराः अपि स्फुरन्ति वक्तुम् आरम्भः। किन्तु बाष्पस्तम्भितकण्ठत्वात् भावना तथा तीव्रा वर्तते। तया तीव्रया भावनया तेषां कण्ठ एव स्तम्भितः। स्तम्भितकण्ठत्वम् अनुक्त्वैव वनं गताः। किमपि वक्तुं न शक्ताः। तस्मात् किमपि अनुक्त्वा अरण्यं गताः इति कथा सुमन्त्रः कथयति। कथम् अनुक्त्वैव वनं गताः इति द्विगुणं मोहं भवतः। तेषाम् एकैकं वचनं वा श्रोष्यामि इति तस्य मनसि आशा आसीत्। वचनमपि नास्ति। किमपि अनुक्त्वा ते वनं गताः। सुमन्त्रः बालाके
उच्यताम् अमात्येभ्यः अप्रतीकारायां दशायां वर्तते महाराज इति मंत्र। अमात्येभ्यः मंत्रिभ्यः उच्यताम् महाराजः अतीव विपन्न स्थितौ वर्तते अप्रतीकारायां। तत्र प्रतीकारः कः कथं सः उज्जीवनीयः इति न जानीमः। तादृश्यां स्थितौ वर्तते। तथा मोहम् उपगतः, संज्ञा नष्टा दशरथस्य। काञ्चुकीयः तथा इति स्कन्धः। देव्यौ कौसल्या च सुमित्रा च महाराजा समाश्वसी समाश्वसी। प्रयत्नानन्तरं किञ्चित् समाश्वस्य दशरथः वदति, अंगं मे स्पृश कौसल्ये न त्वां पश्यामि चक्षुषा रामं प्रति गता बुद्धिः अद्यापि निवर्ति। कौसल्ये त्वं पुरतः एव स्थितासि, किन्तु न किमपि पश्यामि। कि मम नेत्रयोः शक्तिः नष्टा, किमपि द्रष्टुं न शक्नोमि। अतः त्वं मम हस्तं स्पृश, त्वमत्र वर्तसे इति ज्ञायते। अंगं मे स्पृश कौसल्ये न त्वां पश्यामि चक्षुषा। मम बुद्धिः रामं प्रति गता, तत्र गता, अरण्यं गता रामेण साकम्, अद्यापि न निवर्तते। पुत्र राम, यत् खलु मया सन्ततं चिन्तितं तव जन्मनः आरभ्य मम मनसि एषैव चिन्ता आसीत् राम। राज्ये त्वामभिषिच्य सन्नरपतेर्लाभात् कृतार्था प्रजा कृत्वा त्वत्सहजान् समान विभवान् कुर्वात्मनः सन्ततम् इत्यादिश्य च ते तपोवनमितो गन्तव्यम् इत्येतया कैकेय्यायि तदन्यथा कृतम् अहो निःशेषम् एकक्षणे। राम, मम आशा एतादृशी एव आसीत्। त्वां राज्ये अभिषिच्य उत्तम राजस्य लाभात् प्रजाः कृतार्थाः कृत्वा धन्याः कृत्वा एतद्वाक्यं वक्तव्यमासीत्। त्वत्सहजान् त्वद्भ्रातॄन् समानकान्तिविभवान् कुरुष्व, तव समानान् तव भ्रातॄनपि कुरुष्व इति एतावत् आदिश्य मया तपोवनम् इतः गन्तव्यमासीत्। एषा आशा मम हृदये बहुकालपर्यन्तं चिरम् अवर्तत। किन्तु कैकेय्या एकक्षणे तत्सर्वम् अन्यथा कृतम्। सुमन्त्रा उच्यतां कैकेय्याः। कैकेयीं प्रति गत्वा एतद् वद, मम वचनं वद। गतो रामः प्रियन्तेस्तु त्यक्तोऽहमपि जीवितैः क्षिप्रमानीयतां पुत्रः पापं सफलमस्तु। तव अभिलाषः एष एव आसीत् खलु कैकेयी, रामः अरण्यं गच्छतु इति। रामः अरण्यं गतः, अहमपि दशरथः जीवितैः परित्यक्तः। अतः इदानीं तव आशा फलिता। क्षिप्रं शीघ्रम् आनीयतां पुत्रः, तव पुत्रः भरतः शीघ्रम् आनीयताम्। तव यत् पापम् आसीत् तत् सर्वमपि सफलं भवतु। एवं गत्वा कैकेयीं ब्रूहि यदा ज्ञापयति महाराज। अन्तिमः क्षणः प्राप्तः दशरथस्य। मृत्युः समीपे एव वर्तते इति जानाति। आकाशे पितॄन् पश्यति। अन्तिमः क्षणः इति कृत्वा ऊर्ध्वमवलोक्य
आकाशे दृष्ट्वा वदति, अये रामकथाश्रवण संदग्ध हृदय माम् आश्वासयितुम् आगताः पितरः। मम पिता पितामहः प्रपितामहः इति सर्वेपि आगताः। दशरथ, रामकथा श्रवणेन तव हृदयं दग्धं, त्वाम् आश्वासयिष्यामः इति आश्वासयितुं ते आगताः। काञ्चुकीयः प्रविशति, जयतु महाराजः। कोत्र इति पृच्छति। काञ्चुकीयः आगत्य किं कर्तव्यम् इति पृच्छति। आपस्तावत् किञ्चित् जलम् आनीयताम्। यदाज्ञापयति महाराजः इति जयतु महाराजः इमा आपः इति आपः ददाति, जलं ददाति। आचम्य अवलोक्य पश्यति, तत्र प्रपितामहः दिलीपः वर्तते। अयम् अमरपतेः सखा दिलीपः, अमरपतेः इन्द्रस्य सखा दिलीपः। रघुरयम् अत्र भवान् अजः पिता मे। प्रपितामहः पितामहः पिता, किम् अभिगमन कारणं? भवद्भिः सह वसने ममापि न। अस्मान् आहूतवानसि दशरथ, किमर्थम् आहूतवानसि इति। ममापि भवद्भिः सह वसतिः कर्तव्या स्वर्गे, तदर्थम् आहूतः। भवद्भिः सह वसने समयो ममापि तत्र अयं समयः आगतः। राम, वैदेही, लक्ष्मण, अहमितः पितॄणां सकाशं गच्छामि। ते पितरः अयमयम् आगच्छामि इत्युक्त्वा मूर्छया परामृष्टः, मूर्छाक्रान्तः। काञ्चुकीयः यवनिकाम् आस्तृणोति। आहा महाराज इति सर्वेपि रुदन्ति। एवञ्च अस्मिन् द्वितीये अङ्के दशरथस्य रामं प्रति विलापः, दशरथस्य मरणम् इति एतावत् दर्शितम्। तृतीयाङ्कम् आरभते भासः। तृतीयाङ्के काचित् कथा गता। तत्र रामायणवत् भरतागमनं यावत् दशरथस्य शरीरं रक्षितम् इति अत्र दृश्यते। दशरथस्य क्रियाः कृताः। दशरथस्य एका प्रतिमा रचिता। प्रतिमा गृहे इक्ष्वाकुवंश राजानां प्रतिमाः सन्ति। तत्र दशरथस्यापि प्रतिमा स्थापिता। ताः प्रतिमाः द्रष्टुं तिस्रः अपि राज्ञः, राज्ञी कौसल्या, सुमित्रा, कैकेयी इति तिस्रः अपि तां प्रतिमां द्रष्टुम् आगच्छन्ति कस्मिंश्चित् दिने। तस्मिन्नेव दिने भरतः एकया राज्यात् अत्र आगच्छति इति कथा। तथा च तस्मिन् प्रतिमागृहे राज्ञः आगमिष्यन्ति, तिस्रः राज्ञः। तदर्थं विशेषसिद्धता भवति। तत्र महात्मनाम् आगमनकाले तथा सर्वमपि शुद्धं करिष्यते तथा। तत् दृश्यम् अत्र आदौ प्रदर्श्यते। एकं दृश्यम्। तत्र सुधाकारः, सुधा
लैम् स्टोन् इति कथ्यते सुधा इति नाम तां सुधां यः लिम्पति सः सुधाकारः सेवकः तस्य तत् कार्यं सुधाकारः सः सम्मार्जनादीनि कृत्वा सम्मार्जन्य प्रतिमागृहस्य शुद्धिं करोति सः वदति भवतु इदानीं कृतमत्र कार्यम् आर्यसम्भवकस्य आज्ञप्तम् आर्यसम्भवकः नाम भटः तेन आज्ञा कृता एतत् कुरु इति तत्सर्वमपि मया कृतं यावत् मुहूर्तं स्वप्स्यामि स्वापं करिष्यामि इति सः स्वपिति तदा भटः आगच्छति आगत्य सुप्तम् एवं सेवकं दृष्ट्वा तस्य कोपः जायते एतादृश कार्यकाले अयं सुप्तः अतः तं ताडयति ताडयित्वा अंघो दास्यात् पुत्र किमिदानीं कर्म न करोषि अस्मिन् काले अयं कार्यशालायाः कालः तदर्थं वेतनं दीयते त्वं सुप्तोऽसि किमिदानीं कर्म न करोषि इति ताडयति बुद्ध्वा सः उत्थाय उत्तिष्ठति ताडयाम ताडयाम ताडिते त्वं किं करिष्यसि अधन्यस्य मम कार्तवीर्यस्येव बाहुसहस्रं नास्ति बाहुसहस्रेण किं कार्यं किमर्थम् इदानीं बाहुसहस्रम् अपेक्षसे बाहुसहस्रेण त्वां हनिष्यामि पुनरपि तस्य कोपः अधिकः भवति ये हि दास्यामि पुत्र मृते मोक्ष्यामि तावत्पर्यन्तं त्वां ताडयिष्यामि तव मरणकाले एव अहं विरमामि तावत् ताडयामि हृदि सुधाकरः वदति शक्यमिदानीं भक्तः मे अपराधं ज्ञातुं त्वं तु ताडयसि शिक्षां ददासि दण्डं ददासि कस्य अपराधस्य कृते मम अपराधः कः किं ज्ञातुं शक्यं किमर्थं त्वं ताडयसि इति तदा भटः वदति नास्ति किल अपराधः नास्ति ननु मया सन्दिष्टः पूर्वमेव मया आज्ञा कृता भर्तृदारकस्य रामस्य राज्यविभ्रष्टकृत सन्तापेन स्वर्गं गतस्य भर्तुः दशरथस्य प्रतिमागेहं द्रष्टुम् अद्य कौसल्या पुरोगैः सर्वैः अन्तःपुरैः यः आगन्तव्यमिति मया पुनः पूर्वम् उक्तं वा तिस्रः अपि राज्ञः आगमिष्यन्ति दशरथस्य प्रतिमां द्रष्टुं तदर्थं सर्वत्र शुद्धिः कर्तव्या अलङ्करणं कर्तव्यम् इति मया पूर्वम् उक्तं खलु त्वं स्वापं करोषि अतः एव ताड्यसे अत्र इदानीं त्वया किं कृतं तदा सः सुधाकारः वदति पश्यतु भर्ता अपनीत कपोत सन्दानकं तावत् गर्भगृहं कपोताः पारावताः पक्षिणः ते किं कुर्वन्ति यत्र यत्र स्थानं वर्तते तत्र आगत्य नीलं कृत्वा स्वशिशून् पालयन्ति तथा अत्र पारावतानां स्थानमासीत् तत् सर्वमपि मया अपाकृतम् यदि अन्तरेव एते पक्षिणः भवन्ति तर्हि सर्वत्रापि मलविसर्गं कुर्वन्ति
अशुद्धिः भवति। अतः तत्सर्वमपि दूरीकृतम्। अपनीत कपोत संदानकं तावत् गर्भगृहम् सौधवर्णक दत्त चंदन पंचांगुलाः भित्तयः। तस्मिन् काले अयं सम्प्रदायः भित्तिः वर्तते खलु, तत्र अलङ्करणार्थम् हस्ते चन्दनवर्णं कृत्वा तत् भित्तौ क्रियते। तदपि मया कृतं पश्य, भित्तिषु मया सर्वमपि कृतम्। अवसक्तमाल्यदामशोभीनि द्वाराणि, द्वारेषु तोरणमाला कर्तव्या, सा माला अपि कृता। प्रकीर्णाः वालुकाः, वालुकाः सिकताः, ताः सिकताः अपि प्रकीर्णाः तत्र तत्र क्षिप्ताः। तथा च गमनवेलायां पतनं स्खलनं न भवति इति कृत्वा। अत्र इदानीं मया किं न कृतं, यद्यत् आज्ञप्तं तत्सर्वं कृतं खलु, किमर्थं ताडयसि? यद्येवं विश्वस्तो गच्छ। यदि सर्वं कृतं वर्तते तर्हि तवापि हानिर्नास्ति, ममापि हानिर्नास्ति। राज्ञः आगमिष्यति। यावदहमपि सर्वं कृतम् इति अमात्याय निवेदयामि। तस्य अधिकारी अमात्यः, अमात्याय विज्ञापनः कर्तव्यः। अयं प्रवेशकः इति, अयं भागः प्रवेशकः इति कथ्यते। प्रवेशकस्तु नाद्यङ्के इति वदति। आदिमे अङ्के प्रवेशकः न कर्तव्यः, किन्तु अन्येषु अङ्केषु प्रवेशकः कर्तुं शक्यते। तत्र केवलं नीचपात्राणामेव प्रयोगः इति। इदानीम् अङ्कस्य प्रारम्भः। ततः प्रविशति भरतः रथेन सूतश्च। भरतः सावेगं, तस्य हृदये महान् आवेगः वर्तते। एक एव बहुकालं केकयराज्ये स्थितः, वार्ता लब्धा शीघ्रम् आगन्तव्यमिति। कारणं किमिति नोक्तम्। अतः किं कारणं स्यात्, किमर्थं मम उपस्थितिः अयोध्यायां शीघ्रम् अपेक्षिता इति तस्य हृदये आवेगः। सूत चिरं मातुलपरिचयात् अविज्ञातवृत्तान्तोऽस्मि, श्रुतं मया दृढम् अकल्यशरीरो महाराजः इति तदुच्यताम्। सूत प्रति पृच्छति। चिरं मातुलपरिचयात्, मातुलः युधाजित्, कैकेय्याः भ्राता, अस्य मातुलः भवति। मातुर्भ्राता तु मातुलः इति अवरः। एवञ्च सः तत्र तस्य परिचयात् अविज्ञातवृत्तान्तोऽस्मि, अयोध्यायाः वृत्तान्तः कोऽपि भरतेन न ज्ञातः। किन्तु मया श्रुतम् अकल्यशरीरः महाराजः इति। कल्यः इति क्षेमवान्, अकल्यशरीरः अनारोग्येण आमयेन तस्य कल्यता नास्ति इति। अकल्यशरीरो महाराजे इति तदुच्यताम्। पितुर्मे को व्याधिः, अयं पृच्छति मम पितुः व्याधिः कः, तस्य शरीरे कल्यता नास्ति इति श्रुतं। तर्हि को व्याधिः? किन्तु वास्तवी परिस्थितिः नोक्तव्या इति सूताय आज्ञा दत्ता। तस्मात् सः सत्यं वक्तुं न शक्नोति। किन्तु भरतः पृच्छति, तस्मात् मध्ये मार्गं किञ्चित् वक्तव्यम्। अतः वदति हृदयपरितापः खलु महान् इति। हृदयपरितापः अतीव वर्तते दशरथस्य। किमाहुस्तं वैद्याः, वैद्याः तत्र वर्तन्ते, तत्र राजवैद्याः, ते राज्ञः विषये किं वदन्ति, तस्य स्थितिः
परिस्थितिः कीदृशी वर्तते इति किं वदन्ति? अयं वदति सूतः, अतीव बुद्धिमान्, न खलु भिषजस्तत्र निपुणाः, वैद्यानामपि तत्र नैपुण्यं नास्ति, ते न जानन्ति को व्याधिः, हृदयपरितापः वर्तते। पुनः पृच्छति भरतः, किम् आहारं भुङ्क्ते शयनमपि? राजा प्रतिदिनम् आहारं स्वीकरोति खलु, सम्यक् शयनं प्राप्नोति वा? सुप्तः सम्यक् स्वप्नान् पश्यति वा? सूतः वदति, भूमौ स्वपिति। तस्य अर्थद्वयं, भूमौ स्वपिति इत्यस्य मञ्चे न स्वपिति, भूमौ स्वपिति इति एकः अर्थः। भूमौ स्वापः सर्वेषां मरणानन्तरं भवति, भूमौ स्वपिति। आहारं किं भुङ्क्ते? न उपवसति, निरशनः। यदा तस्य प्राणे एव नास्ति तदा आहारं कथं भुङ्क्ते? सः अपि अर्थः भवति, किन्तु भरतं प्रति निरशनः, उपवासं करोति, आशनं न स्वीकरोति। किम् आशा स्यात्, सः जीविष्यति इति आशा वर्तते किम्? दैवं वयं किमपि कर्तुं न शक्नुमः। तदा भरतस्य अतीव संशयः भवति, स्फुरति हृदयं, स्पन्दते, वाहय रथं, शीघ्रं रथम् अयोध्यां प्रति नयामः, यदा ज्ञापयत्यायुष्मान् इति रथं वाहयति। अहोनु खलु रथवेगः। एते अत्र भासस्य प्रकृतिपरिचयः, प्रकृतिवर्णनकौशलं तत् दृश्यते। यदा रथः वेगेन धावति तदा किं भवति? द्रुमाधावन्तीव। सर्वेषामपि अस्माकम् अनुभवः वर्तते, यदा रेलयानेन गच्छामः तदा द्रुमाः पश्चात् धावन्ति इति प्रतिभाति। तथा द्रुमाधावन्तीव, द्रुतरथगति क्षीणविषयाः। नदीमोद्वृत्ताम्बुः निपतति मही नेमिविवरे। यथा नदी गच्छति किन्तु पुरस्तात् कश्चन महान् विघ्नः वर्तते, तदा अम्बु निवर्तते पश्चात्, तथा रथस्य वेगात् भूमिधूलिः उत्तिष्ठति, नेमिविवरे एव। रथस्य या नेमिः, तस्याः नेम्याः विवरे एव धूलिः पतति। नदीमोद्वृत्ताम्बुर्निपतति मही नेमिविवरे। अरव्यक्तिर्नष्टा। चक्रस्य स्पोक्स् इति अराणि भवन्ति, किन्तु यदा रथः अतीव वेगेन धावति तदा अराणि न दृश्यन्ते। अल्पवेगेन यदा चलति तदा अराणि दृश्यन्ते, किन्तु अधिकवेगेन यदा चलति तदा अराणि न दृश्यन्ते। अरव्यक्तिर्नष्टा। स्थितमिव जवात् चक्रवलयं। पश्यामः, चक्रवलयं न धावति, एकत्र एव तिष्ठति इति भाति। जवात् चक्रवलयं। रजश्च अश्वोद्धूतं पतति पुरतो नानुपतति। अश्वोद्धूतं रजः पुरतः पतति, किन्तु अनुसर्तुं न शक्नोति। रथः अतीव वेगेन भवति, धूलिरपि तं वायुरपि तावता वेगेन न आगच्छति इति रथवेगं सम्यक् निरूप्य वदति भरतः। तदा ते आगताः। अयोध्यायाः समीपे वृक्षाः सर्वेपि
अतीव सम्पन्नाः दृश्यन्ते। यथा इदानीमपि राष्ट्रराजधान्यां दिल्ल्यां जनपथे राजपथे अतीव सम्यक् वृक्षाः दृश्यन्ते, हरिद्वर्णाः। तथा दृष्ट्वा वदति, आयुष्मन् सोपस्नेहतया वृक्षाण अभितः खलु अयोध्यया भवितव्यम्। वयम् अयोध्यायाः समीपं प्राप्ताः। सर्वत्र वृक्षाः सोपस्नेहाः दृश्यन्ते, सम्पन्नाः दृश्यन्ते। अतः समीपे एव आगताः। सम्प्रति तदा भरतः वदति, अत्र भासस्य कल्पनाशक्तिः नूनं प्रशंसनीया दृश्यते। यदा अयोध्यां गच्छामि तदा किं किं भविष्यति इति सर्वमपि ऊहित्वा भरतः वदति। तस्य एकैकमपि पदम् अतीव सुन्दरं। स्वजनदर्शनोत्सुकस्य त्वरता मे मनसः। स्वजनाः, पिता, भ्रातरः, मित्राणि इति स्वजनाः वर्तन्ते खलु, तेषां दर्शनोत्सुकः अहम्। अतः मम मनः अतीव त्वरया अयोध्यां गत्वा एतद् भविष्यति इति इदानीमेव आलोचयति, पूर्वमेव आलोचयति। सम्प्रति पतितमिव शिरः पितुः पादयोः। पितुः दशरथस्य पादयोः मम शिरः पतितमिव। तत्र गत्वा पादयोः पतामि, नमस्कारं करोमि। पतितमिव शिरः पितुः पादयोः। स्निह्यते वास्मि राज्ञा संस्थापितः। राज्ञा दशरथेन उत्थापितः। पुत्र उत्तिष्ठ उत्तिष्ठ इति सः पुत्र उत्तिष्ठ उत्तिष्ठ इति स्निह्यता इव राज्ञा अहं समुत्थापितः भविष्यामि। त्वरित उपगता इव भ्रातरः। मम भ्रातरः रामः, लक्ष्मणः, शत्रुघ्नः इति त्रयः भ्रातरः त्वरितम् उपगताः इव इति पूर्वमेव आलोचयति। क्लेदयन्तीव माम् अश्रुभिर्मातरः। मातरः, तिस्रः मातरः, ताः अश्रुभिः बाष्पैः मां क्लेदयन्ति, आर्द्रीकुर्वन्ति। सदृशैति महानिति व्यायतश्चेति भृत्यैरिवाहं स्तुतः सेवया। मम भृत्याः ओ बहुकालानन्तरम् आगतः अयं भरतः। पूर्वं यथा आसीत् तथैव वर्तते सदृशः इति केचित्। न सः इदानीं महान् जातः, अधिकः जातः, व्यायतः, तस्य शरीरे स्थौल्यमागतं, विशालता आगता इति भृत्यैः अहं सेवया स्तुतः इव। परिहसितमिव आत्मनस्तत्र पश्यामि वेषञ्च भाषाञ्च सौमित्रिणा। सौमित्रिः लक्ष्मणः, तस्य भरते अतीव स्नेहः। अतः सौमित्रिणा, ओ तव वेषः इदानीं केकयदेशस्य वेषः अतीव शोभते भरत इति। बहुकालं तत्र स्थित्वा तव वचनेषु व्यत्यासः दृश्यते, तव भाषा एव अन्या जाता इति। मम वेषञ्च भाषाञ्च परिहसति लक्ष्मणः इति अहम् एतत् सर्वम् इदानीमेव चिन्तयामि। तत्र गच्छति मम मनसः त्वरा एतादृशी वर्तते इति। वेषञ्च भाषाञ्च सौमित्रिणा। किन्तु सूतः सर्वं विषयं जानाति। तत्र रामः नास्ति, लक्ष्मणः नास्ति, दशरथः मृतः इति सर्वमपि जानाति, किन्तु न वक्तव्यम्।
इति आदेशः। आत्मगतं वदति, भोः कष्टम्, यदयम् अविज्ञाय महाराज विनाशम् उदर्के निष्फलाम् आशां परिवहन् अयोध्यां प्रवेक्षति कुमारः जानद्भिरपि अस्माभिः न निवेद्यते। वयं जानीमः तथापि तं न निवेदयामः। किमर्थमिति चेत् आदेशः तादृशः वर्तते। ओहो कष्टम्, यदयम् अविज्ञाय महाराज विनाशम् उदर्के निष्फलाम् आशां परिवहन्। उदर्कः उत्तरकालः, उदर्कः फलम् उत्तरम् इति अमरः। तथा च तस्मिन् उदर्के निष्फलाम् आशां परिवहन् अयोध्यां प्रवेक्षति कुमारः जानद्भिरपि अस्माभिः न निवेद्यते। कुतः? पितुः प्राणपरित्यागं मातुरैश्वर्यलुब्धतां ज्येष्ठभ्रातुः प्रवासं च त्रीन् दोषान् को विधास्यति। एतत् सर्वं वक्तुं कस्य धैर्यं? तव पिता मृतः। किमर्थमिति चेत् तव माता ऐश्वर्यलुब्धा सती राज्यं ययाचे, रामस्य वनगमनं ययाचे इति एतत् ज्येष्ठभ्रातुः प्रवासं च त्रीन् दोषान् का विधास्यति। तदा कश्चन भटः प्रविशति, जयतुकुमारः। भद्रा, किं शत्रुघ्नो माम् अभिगतः? मां स्वागतीकर्तुम् अभिगमनं तेन कृतं वा शत्रुघ्नेन? अभिगतः खलु वर्तते कुमारः, उपाध्यायास्तु भवन्तमाह। शत्रुघ्नः स्वागताय सिद्धः, सः आगच्छति, किन्तु किञ्चित् कालानन्तरम् अयोध्या प्रवेष्टव्या, इदानीं न प्रवेष्टव्या इति उपाध्यायाः वदन्ति, ज्योतिषिकाः वदन्ति। किं वदन्ति? एकनाडिकावशेषः कृत्तिका विषयः, तस्मात् प्रतिपन्नायामेव रोहिण्याम् अयोध्यां प्रवेक्षति कुमारः। कृत्तिका नक्षत्र कालः वर्तते, अमङ्गलकालः। अमङ्गलकाले त्वया न प्रवेष्टव्या अयोध्या। एकनाडिका कालसमयः, कालस्य भागः नाडिका इति कथ्यते। एकनाडिका अवशेषः वर्तते। एवञ्च कृत्तिकायां गतायाम् उत्तरनक्षत्रं रोहिणी, कृत्तिका रोहिणी, रोहिण्याम् उपस्थितायाम् अयोध्या प्रवेष्टव्या इति उपाध्यायाः आहुः। तस्मात् सर्वेषामपि इदानीं तत्र प्रतिपालनं वर्तते, ततः भवान् प्रविशतु अयोध्याम्। बाढमेव न मया गुरुवचनम् अतिक्रान्तपूर्वं गच्छत्वम्। एवमेव भवतु, कदापि अहं गुरुवचनं न लङ्घितवान्। इदानीमपि तथा, यदि ते तथा वदन्ति तथैव अहं करिष्यामि। एकनाडिकाकालं स्थित्वा ततः प्रवेक्ष्यामि। यदा ज्ञापयति कुमारः इति सः भटः निष्क्रान्तः। तर्हि कश्चन कालः वर्तते। भरतः चिन्तयति, अथ कस्मिन् प्रदेशे विश्रमिष्ये? भवतु दृष्टम्, एतस्मिन् वृक्षान्तराविष्कृते देवकुले मुहूर्तं विश्रमिष्ये। वृक्षाणां मध्ये देवालयः इव दृश्यते, तत्र अहं मुहूर्तं विश्रम्य ततः अयोध्यां प्रवेक्ष्यामि। तदुभयं भविष्यति, दैवतपूजा विश्रमश्च। विश्रमः कर्तव्यः। यदि देवालये एव विश्रमः क्रियते तर्हि देवदर्शनं च भविष्यति, विश्रमश्च लभ्यते, उभयं सिद्ध्यति। अथ च उपोपविश्य प्रवेष्टव्यानि नगराणि इति सत्समुदाचारः। अयं समुदाचारः अपि वर्तते, रूढिः इति ब्रूमः।
किमर्थमिति चेत् कस्मिन्नपि नगरे सहसा न प्रवेष्टव्यं, तत्र उपविश्य तदनन्तरं प्रवेष्टव्यम् इति। तस्मात् स्थाप्यतां रथः इति सूतं प्रति वदति। यदा ज्ञापयत्यायुष्मान् रथं स्थापयति, रथादवति इति वदति। सूत एकान्ते विश्रामय अश्वान्, अश्वानामपि विश्रमः अपेक्षणीयः। अतः यदा ज्ञापयत्यायुष्मान् इति सूतः निर्गतः। इदानीं किञ्चित् गत्वा अवलोक्य वदति, साधु मुक्त पुष्प जलाविष्कृताः बलयः दत्तचंदन पंचांगुलाः भित्तयः अवसक्त माल्य दाम शोभीनि द्वाराणि प्रकीर्णाः बालुकाः किन्नु खलु पार्वणोऽयं विशेषः। सा पश्यति, तस्मिन् दिवसे अतीव सर्वमपि शुद्धीकृतं, पंचांगुल चिह्नानि कृतानि, एतत् सर्वं पार्वणः अयं विशेषः, पर्वसम्बन्धी पार्वणः, पार्वणः अयं विशेषः। अथवा आह्निकम् आस्तिक्यं, प्रतिदिनमपि आस्तिक्यं देव श्रद्धा वर्तते, तस्मादेवं कुर्वन्ति वा। कस्य नु खलु दैवतस्य स्थानं भविष्यति, कस्य देवस्य, विष्णोर्वा शिवस्य वा कुमारस्य वा इति। नेह किंचित प्रहरणं ध्वजो व बहिश्चिन्नं दृश्यते। यदि विष्णोः देवालयः तर्हि शंखः चक्रम् इत्यादिकं दृश्यते। यदि शिवस्य देवालयः त्रिशूलं नन्दी इत्यादिकं दृश्यते। अत्र किमपि न दृश्यते। प्रहरणं नाम आयुधं, ध्वजः, किमपि बहिः न दृश्यते। भवतु प्रविश्य ज्ञास्ये इति प्रविश्य अवलोक्य, अहो क्रियामाधुर्यं पाषाणानां, तत्र प्रतिमाः पश्यति। शिवानाम् अतीव माधुर्यं वर्तते, सौन्दर्यं वर्तते। किं नु खलु चतुर्दैवतोऽयं स्तोमः। इदानीं काम्प्लेक्स् इति कथयन्ति। एक एव देवः न, अपि तु अत्र एकः देवः तत्र एकः देवः इति पश्य, तस्य स्तोमः इति नाम। चतुर्दैवतोऽयं स्तोमः। चत्वारि दृश्यन्ते प्रतिमाः, चतस्रः प्रतिमाः दृश्यन्ते इति कृत्वा। अथवा यानि तानि भवतु, अस्ति तावन् मे मनसि प्रहर्षः। अत्र आगमनेन मम हृदयस्य प्रसन्नता जायते। अतः यस्य कस्यापि देवस्य देवालयः भवतु, कामं दैवतमित्येव युक्तं नमयितुं शिरः वार्षलस्तु प्रणामस्यात् अमन्त्रार्चित दैवतः। दैवतम् इति एतावन्मात्रेण शिरः नमयितुं युक्तं। यत्किमपि दैवतं भवतु, अमन्त्रार्चित दैवतः, मन्त्रैर्विना यदा अयं देवः इति ज्ञायते तदा तत्सम्बन्धी मन्त्रः उच्यते, उच्चार्यते, नमस्कारः क्रियते। तदज्ञात्वा केवलं नमस्कारः क्रियते चेत् वृषलानाम् इव, वृषलाः संस्कारहीनाः, तेषां नमस्कार इव भवति इति नमस्कर्तुं प्रयतते। तदा देवकुलिकः, तस्य देवालयस्य अर्चकः देवकुलिकः। देवकुलम् इति शब्दादेव कन्नडभाषायां देगुलम् इति पदम् आगतम्। देवकुलम्, देगुलम् इति जातं। तत्र यः कार्यं करोति सः देवकुलिकः। भोः नैमित्तिकावसाने प्राणिधर्मम् अनुतिष्ठति मयि, को नु खलु अयम् आसां प्रतिमानाम् अल्पान्तराकृतिरिव प्रतिमागृहं प्रविष्टः। नित्यकर्म सम्पूर्णम्, यत् अर्चनं कर्तव्यं तत्सर्वं सम्पूर्णम्। तदनन्तरम् अहं प्राणिधर्मम् अनुतिष्ठामि, कार्यं समाप्तं खलु इति।
एवं मयि कृतवती अयं कश्चन प्रविष्टः अत्र याः प्रतिमाः वर्तन्ते तासां प्रतिमानाम् अल्पान्तराकृतिः तस्मिन्नेव वंशे जातः खलु अल्पान्तराकृतिरिव प्रतिमागृहं प्रविष्टः भवतु प्रविश्य ज्ञास्ये भरतः नमोस्तु इति वदति नमोस्तु इति प्रतिमां प्रति तत्र नमस्कारं कर्तुं प्रयत्नः देवकुलिकः वदति न खलु प्रणामः कार्यः नमस्कारः न कर्तव्यः भरतस्य कोपः आगच्छति मातावद्भोः वक्तव्यं किञ्चित् अस्मासु विशिष्ट प्रतिपाल्यते किं कृतः प्रतिषेधोऽयं नियमप्रभविष्णुता राजकुमारः अज्ञात्वा एवं न खलु नमस्कारः कर्तव्यः इति वदति वक्तव्यं किञ्चित् अस्मासु अस्मान् प्रति किमपि वक्तव्यं वर्तते वा विशिष्टः परिपाल्यते विशिष्टः कोऽपि सेलिब्रिटीस् इति कथ्यते तादृशः कोऽपि प्रतिपाल्यते किं कृतः प्रतिषेधोऽयं कस्मात् अयं नमस्कारप्रतिषेधः क्रियते नियमप्रभविष्णुता केषाञ्चित् तस्मिन् स्थाने स्थितानाम् अधिकारः भवति मम आज्ञां विना न कश्चित् एवं कुर्यात् अत्र नागच्छति एवं करोषि वा इति पृच्छति देवकुल न खल्वेतैः कारणैः प्रतिषेधयामि भवति एतानि कारणानि न सन्ति तथा मया प्रतिषेधः क्रियते किन्तु दैवतशङ्कया ब्राह्मणजनस्य प्रणामं परिहरामि क्षत्रियाः अत्र भवन्तः क्षत्रियैः ब्राह्मणाः नमस्कर्तव्याः ब्राह्मणैः केवलम् आशीर्वादः कर्तव्यः ब्राह्मणैः नमस्कारः न कर्तव्यः अतः अत्र न दैवतानि प्रतिमाः सन्ति किन्तु न दैवतानां प्रतिमाः अत्र भवन्तः क्षत्रियाः अतः ब्राह्मणैः एवं नमस्कारः न कर्तव्यः इति एतावन्मात्रं मया उक्तम् एवं क्षत्रियाः यत्र भवन्तः अथ के नाम अत्र भवन्तः इक्ष्वाकवः इक्ष्वाकव इति एते ते अयोध्याभक्तानां एते दैवतानाम् असुरपुरवधे गच्छन्ति अभिसरीम् एते शक्रलोके सपुरजनपदाः यान्ति स्वसुकृतैः एते प्राप्नुवन्तः स्वभुज बलजितां कृत्स्नां वसुमतीम् एते मृत्युनाये चिरम् अनवसिताः छन्दं मृगयतः इति तेषाम् इक्ष्वाकूणां प्रभावं वर्णयति एते देवतानामपि साहाय्यं कुर्वाणाः सन्ति इति भो यदृच्छया खलु मया महत् फलम् आसादितम् अभिधीयतां कस्तावदत्र भवान् इति एकैकमपि पृच्छति अयं खलु तावत् सन्निहित सर्वरत्नस्य विश्वजितो यज्ञस्य प्रवर्तयिता प्रज्वलित धर्म प्रदीपो दिलीपः नमोस्तु धर्मपरायणाय अभिधीयतां कस्तावदत्र भवान् अयं खलु तावत् संवेशनोत्थापनयोः अनेक ब्राह्मण जन सहस्र प्रयुक्त पुण्याः शब्दरवो रघुः अहो बलवान् मृत्युः एतामपि रक्षाम् अतिक्रान्तः नमोस्तु ब्राह्मण जन आवेदित राज्यफलाय अभिधीयतां कस्तावदत्र भवान् अयं खलु तावत् प्रिया वियोग निर्वेद परित्यक्त राज्यभारो नित्यावभृत स्नान प्रशांत रजाः अजः नमोस्तु श्लाघनीय तपश्चर्याय तदनन्तरम् अन्या प्रतिमा वर्तते दशरथस्य प्रतिमाम् अवलोकयन् पर्याकुलः कस्य प्रतिमा भवितुमर्हति भोः बहुमानं व्याक्षिप्तेन मनसा सुव्यक्तं नावधारितम् अभिधीयतां कस्तावदत्र मया तत्र कोऽपि दोषः कृतः विज्ञाने इति प्रतिभाति
पुनः कः कः इति वदायति। अयं दिलीपः पितृपितामहो महाराजस्य, ततस्ततः अत्र भवान् रघुः पितामहो महाराजस्य, ततस्ततः अत्र भवान् अजः पिता तातस्य। किमिति किमिति? अयं दिलीपः, अयं रघुः, अयम् अजः। भवन्तं किञ्चित् पृच्छामि, धरमाणानामपि प्रतिमाः स्थाप्यन्ते? धरमाणाः इति जीवन्तः, जीवतामपि प्रतिमा स्थाप्यते किं? मम पिता दशरथः जीवते, तस्यापि प्रतिमा अत्र कृता वा? न खलु, अतिक्रान्तानामेव, मृतानामेव। तेन हि आपृच्छे भवन्तं, टाटा टु यू इति आपृच्छे भवन्तम् इति। अहं गमिष्यामि, त्वया साकं न भाषिष्ये, तिष्ठ इति देवकुलिकः वदति। येन प्राणश्च राज्यञ्च स्त्रीशुल्कार्थे विसर्जितः, इमां दशरथस्य त्वं प्रतिमां किं न पृच्छसे? यः दशरथः स्त्रीशुल्कार्थे प्राणश्च राज्यञ्च विसर्जिताः, इमां दशरथस्य त्वं प्रतिमां किं न पृच्छसे? तदा तस्य स्थिरं भवति, इयं दशरथस्य एव प्रतिमा, दशरथः मृतः इति इदानीं ज्ञायते। तात मूर्छितः पतति, पुनः प्रत्यागम्य हृदय भव सकामं यत्कृते शङ्कसे त्वं शृणु पितृनिधनं तत् गच्छ धैर्यं च तावत्। स्पृशति तु यदि नीचो मामयं शुल्कशब्दः, तथा च भवति सत्यं तत्र देहो विशोध्यः, मम देह एव अर्पणीयः। यदि शुल्कशब्दः मम स्पृशति, अनेन उच्यमानम् यदि सत्यं, तर्हि मम देशः विशोध्यः। आर्य आर्य इति इक्ष्वाकुकुलालापः खलु। कच्चित् कैकेयी पुत्रो भरतो भवान् ननु? अथ किं दशरथपुत्रो भरतोऽस्मि, न कैकेय्याः। तेन हि आपृच्छे भवन्तः, तर्हि त्वया साकम् अहं न भाषिष्ये इति। यस्य भरतस्य कृते रामः वनं प्रेषितः, तेन साकम् अहं न भाषिष्ये। तिष्ठ शेषमपि दीयताम्, तागतिः श्रूयताम्। उपरतः तत्र भवान् दशरथः, उपरतः मृतः, तत्र भवान् दशरथः मृतः। सीता लक्ष्मण सहायस्य रामस्य वनगमन प्रयोजनं न जाने, स तु वनं गतः, तत्र कारणं किमिति न जाने। कथं कथं आर्योऽपि वनं गतः, न केवलं पिता मृतः, आर्यः भ्रातापि वनं गतः। कुमार समाश्वसे समाश्वसे। अयोध्याम् अटवीभूतां पित्रा भ्राता च वर्जितां, पिपासार्तो अनुधावामि क्षीणतोयां नदीमिव। आर्य विस्तरश्रवणं मे मनसः स्थैर्यमुत्पादयति, तत्सर्वम् अनवशेषम् अभिधीयताम्। कारणं किम् इत्यपि कथ्यताम्। देवकुलिकः श्रूयताम्। तत्र भवता राज्ञा अभियुज्यमाने तत्र भवति रामे भवतः जनन्या अभीतं किल। तिष्ठ तं श्रुत्वा शुल्कदोषं मम तु भवतु मम सुतो राजेत्यभिहितं, तद्धैर्येण अश्वसत्या व्रजसुत वनमिति आर्योऽपि अभिहितः। तं दृष्ट्वा बद्धचीरं निधनम् असदृशं राजा ननु गतः, पात्यन्ते दिक्प्रलापाः ननु मयि सदृशाः शेषाः। माता शुल्कदोषं स्मृत्वा मम सुतः राजा भवतु इति मम मात्रा अभिहितं खलु। तद्धैर्येण हे सुता राम वनं व्रज इत्यपि अभिहितं किल। तं बद्धचीरं दृष्ट्वा राजा
असदृशं निधनं गतः। तस्य सदृशं निधनं कीदृशम् इति चेत् युद्धे सायुधः शत्रुभिः युध्यमानः यदि म्रियते तत्सदृशं मरणम्। अथवा वानप्रस्थो भूत्वा वने गत्वा तपः कृत्वा शरीरत्यागः योगेन इति सदृशम्। किन्तु तद्वयमपि नासीत्, असदृशं मृत्युं गतः राजा। अतः मयि भरते प्रकृतिभिः प्रजाभिः शेषाः दिक् प्रलापाः पात्यन्ते। एतत् खलु तदा राज्ञः आगतः कौसल्यादयः। तस्मात् भटः वदति उत्सरत उत्सरत आर्याः उत्सरत। अये काले खल्वागता देव्यः पुत्रे मोहमुपागते हस्तस्पर्शो हि मातॄणाम् अजलस्य जलाञ्जलिः। अयं भरतः मूर्छितः पतितः, अतः मातॄणां हस्तस्पर्शः भवति चेत् अजलस्य जलाञ्जलिः भवति, सः उत्तिष्ठति। अतः काले खलु आगतः। सुमन्त्रः वदति इत इतो भवत्यः इदं गृहं तत् प्रतिमा नृपस्य नः समुच्छ्रयो यस्य स हर्म्य दुर्लभः अयन्त्रितैः अप्रतिहारिकागतैः विना प्रणामं पथिकैरुपास्यते। भवत्यः न खलु प्रवेष्टव्यम्। अयं हि पतितः कोऽपि वयस्थ इव पार्थिवः तरुणः दशरथः इव अत्र कश्चित् पतितः वर्तते। देवकुलिकः वदति परशङ्काम् अलङ्कर्तुं गृह्यतां भरतोऽख्यात्। तदा देव्या हा जाता भरता इति वदन्ति। आर्या जेतु महाराजः इति वक्तुं प्रवृत्तः अर्धोक्ते विरमति। अहो स्वरसादृश्यं मन्ये प्रतिमास्थो महाराजो व्याहरति इति। अथ मातॄणाम् इयं कावस्था। देव्याः वदन्ति जाता एषा न अवस्था। भवत्याः निगृह्यताम् उत्कण्ठा। सर्वसमुदाचारसन्निकर्षस्तु मां सूचयति कच्चित् ताता सुमन्त्रो भवान् ननु। कुमार अथ किं सुमन्त्रोऽस्मि। अन्वास्यमानः चिरजीवदोषैः कृतघ्नभावेन विडम्यमानः अहं हि तस्मिन् नृपतौ विपन्ने जीवामि शून्यस्य रथस्य सूतः। अभिवादनक्रमम् उपदेष्टुमिच्छामि मातॄणां। बाढम् इयं तत्र भवतो रामस्य जननी देवी कौसल्या। अम्बा अनपराधोऽहम् अभिवादये। मम अपराधः अत्र नास्ति। जाता निस्सन्तापो भव। आकृष्टैवास्मि अनुगृहीतोऽस्मि। ततस्ततः इयं तत्र भवतो लक्ष्मणस्य जननी देवी सुमित्रा। अम्बा लक्ष्मणेन अतिसन्धितो अहम् अभिवादये। अहं वञ्चितः। रामस्य सेवायां सः पात्रं प्राप्तवान्, मया किमपि न लब्धं। वन्दे अहम्। ततस्ततः इयं ते जननी सरोषम् उत्थाय पापे मम मातुश्च मध्यस्थात्वं न शोभते। गंगा यमुनयोर्मध्ये कुनदीव प्रवेशिता। गंगा सदृशी कौसल्या, यमुना सदृशी सुमित्रा। तयोर्मध्ये नगरस्य मालिन्यं वहन्ति कुनदी इव त्वं प्रविष्ट। त्वं न शोभसे। जाता मया किं कृतमिति वदसि। वयम् अयशसा चीरेण आर्यः नृपः गृहमृत्युना प्रतत रुजितैः कृत्स्ना अयोध्य मृगैः सह लक्ष्मणः द्वैततनया शोकेन अम्बाः स्नुषा अध्वपरिश्रमयैः हिगिति वचसा च उग्रेण आत्मा त्वया ननु योजिताः। इदानीमपि पृच्छसि किं मया कृतमिति। जाता
सर्व समुदाचार मध्यस्थः किं न वन्दसे मातरम मातरमिति अम्बा त्वमेव मे माता अम्बा अभिवादये भगिनी इयं ते जननी आसीत् पुरा न तु इदानीम् इदानीं सा मम माता नास्ति पश्यतु भवती त्यक्त्वा स्नेहं शीलसङ्क्रान्तदोषैः पुत्रास्तावन्न पुत्राः क्रियन्ते लोके अपूर्वं स्थापयामि एष धर्मं भर्तृद्रोहात् अस्तु माताप्यमाता लोके जनाः वदन्ति पुत्रः अपि अपुत्रः जातः कर्तव्य अकरणेन इति मातृसेवां न कृतवान् पितृसेवां न कृतवान् इति अपुत्रः इति लोके वदन्ति किन्तु नूतनं धर्मं स्थापयामि इयं माता अमाता भवतु जाता महाराजस्य सत्यवचनं रक्षन्त्या मया तथा उक्तम् किमिति किमिति पुत्रको मे राजा भवतु इति अथ स इदानीम् आर्योऽपि भवत्याः कः सः रामः तव पुत्रः न किम् पितुर्मे नौरसः पुत्रः न क्रमेण अभिषिच्यते दयिता भ्रातरो न स्युः प्रकृतीनां न रोचते केन कारणेन त्वं तथा कृतवती मम पुत्र एव भवतु इति जाता शुल्कलुब्धानुव प्रष्टव्या पूर्वं शुल्कं तथा विवाहकाले मम विवाहकाले आसीत् अतः एवं कृतं भवतु राज्यं पृच्छतां किन्तु रामः 14 वर्षाणि वनं गच्छतु इति शुल्के किं कुत्र उक्तं वल्कलैर्हृतराज्यश्रीः पदातिः सह भार्यया वनवासं त्वया आज्ञप्तः शुल्केऽप्येतद् उदाहृतं किमर्थम् एवं कृतं जाता देशकाले निवेदयिष्यामि अयशसि यदि लोभः कीर्तयित्वा किमस्मान् किमु नृपफलतर्षः किं नरेन्द्रो न दद्यात् यदि राज्यफल आसक्तिः तव आसीत् दशरथः किं वा न दत्तवान् तुभ्यम् अथ तु नृपतिमातेति एवं शब्दः तवेष्टः वदतु भवती सत्यं वदतु किं तव आर्यः रामः न पुत्रः कष्टं कृतं भवत्या त्वया राज्यैशिन्या नृपतिरसुभिर्नैव गणितः सुतं ज्येष्ठं च त्वं व्रजवनमिति प्रेषितवती न शीर्णं यदृष्ट्वा जनकतनयां वल्कलवती अहो धात्रा सृष्टं भवति हृदयं वज्रकठिनं सीतां तादृशीं सीतां वल्कलं धारयन्तीं दृष्ट्वापि तव हृदयं न भिन्नं वज्रकठिनं तव हृदयं ब्रह्मणा कृतम् इति चिन्तय कुमारा एतौ वसिष्ठ वामदेव सह प्रकृतिभिः अभिषेकं पुरस्कृत्य भवन्तं प्रत्युद्गतौ विज्ञापयतः गोपहीना यथा गावः विलयं यान्ति अपालिताः एवं नृपतिहीना हि विलयं यान्ति वै प्रजाः तस्मात् राज्यं गृह्णेष्व अभिषेकं कुरुष्व अनुगच्छन्तु मां प्रकृतयः अभिषेकं विसृज्य क्व भवान् यास्यति अभिषेकमिति अत्र भवत्यै कैकेयी दीयतां तस्याः अभिषेकः क्रियताम् क्व भवान् यास्यति तत्र यास्यामि यत्रासो वर्तते लक्ष्मणप्रियः नायोध्यातं विना अयोध्या सायोध्या यत्र राघव यत्र लक्ष्मणप्रियः राघवः वर्तते तत्रैव गमिष्यामि तम रामं विना अयोध्या न अयोध्या यत्र रामः वर्तते तत्रैव अयोध्या तस्मात् तत्र गमिष्यामि अयोध्यां गमिष्यामि इति तृतीयः अङ्कः एतावता समयेन कालो गतः अतः आगामिनि शनिवासरे चतुर्थम् अङ्कं वयं द्रक्ष्यामः।
भासस्य कीदृशी रचना भावनाः कथं वचने वचने उद्भवन्ति इति वयं द्राक्ष्मः। भासस्य नाटकानि पठित्वा पठित्वा धन्याः भवामः। पुनः पुनः पठित्वापि तत्र रुचिः भवति। सर्वेभ्यो नमः।